ॐ नमः क्षीराब्धिवासाय नागपर्यङ्कशायिने नमः श्रीकरसंस्कृष्ट दिव्यपादाय वैष्णवे नमस्ते योगनिद्राय योगान्तर्भाविताय च तार्क्ष्यासनाय देवाय गोविन्दाय नमो नमः नमः क्षीराब्धिकल्लोलस्पृष्टमात्राय शाङ्गिणे नमो रविन्दपादाय पद्मनाभाय वैष्णवे भक्तार्चितसुपादाय नमो योगप्रियाय वै शुभङ्ग य सुनेत्राय माधवाय नमो नमः सुकेशाय सुनेत्राय सुललाटाय चक्रिणे सुवक्त्राय सुकर्णाय श्रीधराय नमो नमः सुवक्षसे सुनाभाय पद्मनाभाय वै नमः सुभ्रुवे चारुदेहाय चारुदन्ताय शार्ङ्गिणे चारुजङ्घाय देव्याय केशवाय नमो नमः सुनखाय सुशान्ताय सुविद्याय गदाभृते धर्मप्रियाय देवाय वामनाय नमो नमः असुरघ्नाय चोग्राय रक्षोघ्नाय नमो नमः देवानामार्तिनाशाय कृते नमः नमस्ते लोकनाथाय रावणान्तकृते नमः ॐ नमः क्षीराब्धिवासाय नागपर्यङ्कशायिने नमः श्रीकरसंस्कृष्टदिव्यपादाय वैष्णवे नमस्ते योगनिद्राय योगान्तर्भाविताय च तार्क्षाक्षनाय देवाय गोविन्दाय नमो नमः नमः क्षीराब्धिकल्लोलस्पृष्टमात्राय शाङ्गिणे नमो रविन्दपादाय पद्मनाभाय वैष्णवे भक्तार्षितसुपादाय नमो योगप्रियाय वे शुभाङ्गाय य सुनेत्राय माधवाय नमो नमः सुकेशाय सुनेत्राय सुललाटाय चक्रिणे सुवक्त्राय सुकर्णाय श्रीधराय नमो नमः सुवक्षसे सुनाभाय पद्मनाभाय वै नमः सुभ्रुवे चारु चारुदेहाय चारुदन्ताय शार्गिणे चारुजङ्घाय देव्याय केशवाय नमो नमः सुनखाय सुशान्ताय सुविद्याय गदाभृते <us> धर्मप्रियाय देवाय वामनाय नमो नमः असुरघ्नाय चोग्राय रक्षोघ्नाय नमो नमः देवानामार्तिनाशाय भीमकर्मकृते नमः नमस्ते लोकनाथाय रावणान्तकृते नमः ॐ नमः क्षीराब्धिवासाय नागपर्यङ्कशायिने नमः श्रीकरसंस्पृष्टदिव्यपादाय वैष्णवे नमस्ते योगनिद्राय योगान्तर्भाविताय च तार्क्ष्यासनाय देवाय गोविन्दाय नमो नमः नमः क्षीराब्धिकल्लोलस्पृष्टमात्राय शाङ्गिणे नमो रविन्दपादाय पद्मनाभाय वैष्णवे भक्तार्षितसुपादाय नमो योगप्रियाय वै शुभाङ्गाय य सुनेत्राय माधवाय नमो नमः सुकेशाय सुनेत्राय सुललाटाय चक्रिणे सुवक्त्राय सुकर्णाय श्रीधराय नमो नमः सुवक्षसे सुनाभाय पद्मनाभाय वै नमः सुभ्रुवे चारुदेहाय चारुदन्ताय शार्ङ्गिणे चारुजङ्घाय देव्याय केशवाय नमो नमः सुनखाय सुशान्ताय सुविद्याय गदाभृते धर्मप्रियाय देवाय वामनाय नमो नमः असुरघ्नाय चोग्राय रक्षोघ्नाय नमो नमः देवानामार्तिनाशाय भीमकर्मकृते नमः नमस्ते लोकनाथाय रावणान्तकृते नमः ॐ नमः क्षीराब्धिवासाय नागपर्यङ्कशायिने नमः श्रीकरसंस्पृष्ट दिव्यपादाय वैष्णवे नमस्ते योगनिद्राय योगान्तर्भाविताय च तार्चाक्षनाय देवाय गोविन्दाय नमो नमः नमः क्षीराब्धिकल्लोलस्पृष्टमात्राय शाङ्गिणे नमो रविन्दपादाय पद्मनाभाय वैष्णवे भक्तार्चितसुपादाय नमो योगप्रियाय वै शुभाङ्गाय य सुनेत्राय माधवाय नमो नमः सुकेशाय सुनेत्राय सुललाटाय चक्रिणे सुवक्त्राय सुकर्णाय श्रीधराय नमो नमः सुवक्षसे सुनाभाय पद्मनाभाय वै नमः सुभ्रुवे चारुदेहाय चारुदन्ताय शाङ्गिणे चारुजङ्घाय दिव्याय केशवाय नमो नमः सुनखाय सुशान्ताय सुविद्याय गदाभृते धर्मप्रियाय देवाय वामनाय नमो नमः असुरघ्नाय चोग्राय रक्षोघ्नाय नमो नमः देवानामार्तिनाशाय भीमकर्मकृते नमः नमस्ते लोकनाथाय रावणान्तकृते नमः ॐ नमः क्षीराब्धिवासाय नागपर्यङ्कशायिने नमः श्रीकरसंस्पृष्टदिव्यपादाय वैष्णवे नमस्ते योगनिद्राय योगान्तर्भाविताय च तार्क्षाक्षनाय देवाय गोविन्दाय नमो नमः नमः क्षीराब्धिकल्लोलस्पृष्टमात्राय शाङ्गिणे नमो रविन्दपादाय पद्मनाभाय वैष्णवे भक्तार्चितसुपादाय नमो योगप्रियाय वै शुभाङ्गाय य सुनेत्राय माधवाय नमो नमः सुकेशाय सुनेत्राय सूललाटाय चक्रिणे सुवक्त्राय सुकर्णाय श्रीधराय नमो नमः सुवक्षसे सुनाभाय पद्मनाभाय वै नमः सुभ्रुवे चारुदेहाय चारुदन्ताय शार्ङ्गिणे चारुजङ्घाय देव्याय केशवाय नमो नमः सुनखाय सुशान्ताय सुविद्याय गदाभृते धर्मप्रियाय देवाय वामनाय नमो नमः असुरघ्नाय चोग्राय रक्षोघ्नाय नमो नमः देवानामार्तिनाशाय कृते नमः नमस्ते लोकनाथाय रावणान्तकृते नमः ॐ नमः क्षीराब्धिवासाय नागपर्यङ्कशायिने नमः श्रीकरसंस्पृष्ट दिव्यपादाय वैष्णवे नमस्ते योगनिद्राय योगान्तर्भाविताय च तार्चाक्षनाय देवाय गोविन्दाय नमो नमः नमः क्षीराब्धिकल्लोलस्पृष्टमात्राय शाङ्गिणे नमो रविन्दपादाय पद्मनाभाय वैष्णवे भक्तार्चितसुपादाय नमो योगप्रियाय वै शुभाङ्गाय य सुनेत्राय माधवाय नमो नमः सुकेशाय सुनेत्राय सुललाटाय चक्रिणे सुवक्त्राय सुकर्णाय श्रीधराय नमो नमः सुवक्षसे सुनाभाय पद्मनाभाय वै नमः सुभ्रुवे चारुदेहाय चारुदन्ताय शार्ङ्गिणे चारुजङ्घाय दिव्याय केशवाय नमो नमः सुनखाय सुशान्ताय सुविद्याय गदाभृते धर्मप्रियाय देवाय वामनाय नमो नमः असुरघ्नाय चोग्राय रक्षोघ्नाय नमो नमः देवानामार्तिनाशाय भीमकर्मकृते नमः नमस्ते लोकनाथाय रावणान्तकृते नमः